श्री विष्णु सहस्रनाम श्लोक में श्री विष्णु के 1000 नाम। नमो भगवते वासुदेवाय। विश्वण विष्णु वषट्कारो भूत भव्य भवत प्रभुः। भूतकृत भूतभृत भावो भूतात्मा भूत भावनः। भूतात्मा परमात्मा च मुक्ताना परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च। योगो योगविदा नेता प्रधान पुरुषेश्वरः। नारसिंहः पुः श्रीमान केशवः पुरुषोत्तमः। सर्वः शर्वः शिवः स्थाणु भूतादि निधि अव्ययः। संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः। अप्रमेयो हृषीकेशः पद्मनाभोमर प्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः। प्रभूतः त्रिक्कुब्धाम पवित्रं मंगलं परं। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान्। सुरेशः शरण शर्म विश्वरेताः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादि अच्युतः। वृषाक्पि अमेयात्मा सर्वयोगविनिःसृतः। वसु वसुम्नाः सत्यः समात्मा सम्मितः समः। अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतः स्थाणु वरारोहो महात्पाः। सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यंगो वेदांगो वेदवित् कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुव्यूह चतुदंष्ट्र चतुभुजः। भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः। अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदायोगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः। अनिर्देशवपुः श्रीमान अमेयात्मा महादृधृक्। महेशवासो महीभर्ता श्रीनिवासः सतागतिः। अनिरुद्धः सुरानंदो गोविंदो गोविदाम्पतिः। मरीचि दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक् सिंहः संधाता संधिमान स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः। गुरुः गुरुत्मो धामः सत्यः सत्यपराक्रमः। निमिषो निमिषः स्रग्वी वाचस्पति उदारधीः। अग्रणी ग्रामणीयः श्रीमान न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः। अह संवर्तको वहनीयः अनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः। सत्कर्ता सकृतः साधु जहनु नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत शुचिः। सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुरः। नैक्रूपो बृहदरूपः शिपिविष्टः प्रकाशनः। ओज तेजोद्युतिधरः प्रकाश आत्मा प्रतापनः। ऋद्धः स्पष्टाक्षरो मंत्र चंद्रांशु भास्करद्युतीयः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्म पराक्रमः। भूतभव्यभवत्नाथः पवनः पावनोऽनलः। कामः कामकृत कान्तः कामः कामप्रदः प्रभुः। युगादिकृत युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधा क्रोधकृत कर्ता विश्वबाहु महीधरः। अच्युतः प्रथितः प्राणः प्रान्दो वास्वानुजः। अपाम निधिर्धिष्ठानम् अप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहड भानु आदिदेवः पुरंदरः। अशोक तारण तारः शूरः शौरी जनेश्वर। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शर्भो भीमः समयज्ञो हविर्हर्यः। सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतु दामोदरः सः। महीधरो महाभागो वेगवानमिताशनः। द्भवः क्षोभो देवः श्रीगर्भः परमेश्वरः। कर्ण कारणकर्ता विकर्ता गहनो गुह। व्यवसायो व्यवस्थानः संस्थानः स्थान्दो ध्रुवः। परर्द्वियः परम स्पष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयोनयः। वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावर स्थाणुः प्रमाण बीजं व्ययम्। अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्ठो अभूर्धर्मयुपो महामखः। नक्षत्रनेमी नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यष्ट क्रतुः सत्रं सतागतीयः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्त धर्मकृत धर्मी सत्सत्क्षरणक्षरण। अविज्ञाता सहस्त्रांशु विधाता कृतलक्षणः। गभस्तिनेमियः सत्त्वस्थः सिंहो भूत महेश्वरः। आदिदेवो महादेवो देवेशो देवभृद् गुरुः। उत्तरो गोप्तिर्गोप्ता ज्ञानगमयः पुरातनः। शरीर भूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपः सोमः पुरुजित् पुरुषोत्तमः। विनयो जयः सत्यसन्धो दाशार्हः सात्वतापतिः। जीवो विनेता साक्षी मुकुन्दो अमित विक्रमः। अम्भोनिधिर्नन्तात्मा महोद्धिशोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीप्तियः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधाः स्वाङ्गोजितः कृष्णो दृढः संकर्षणो अच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महाम्नाः। भगवान भगानंदी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः। दिवि स्पृक् सर्वदृक् व्यासो वाचस्पति अयोनिजः। त्रिसामा सामगः साम निर्वाण भेषजं भिषक्। संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम्। शुभांगः शान्तिदः स्रष्टा कुमुदः कुवलेशयः। गोहितो गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः। श्रीवत्सवक्षाः श्रीवासः श्रीप्तिः श्रीमता वरः। श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः। स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वर। विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः। उदीर्णः सर्वत चक्षुर्निशः शाश्वतस्थिरः। भूषो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुंभो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नोमित विक्रमः। कालनेमिनिः वीरः शौर्यः शूर्जनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हर्यः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देशवपुर्विष्णु वीरोऽनन्तो धनञ्जयः। ब्राह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः। ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महावीः। स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोता रणप्रियः। पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः। मनोज्वस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुना हविः। सद्गतिः सकृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासुनिलोऽनलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिंहारमूर्ति दीप्तमूर्ति अमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः सवः कह कि यत्तत् पद्मनुत्तमम्। लोकबंधु लोकनाथो माधवो भक्तवत्सलः। सुवर्णो वर्णो हेमांगो वरांग चंदनांगदी। वीरहा विषमः शून्यो घृताशीर्चलश्चलः। अमानी मान्दो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधा धराधरः। तेजोवृषो द्युतिधरः सर्वशस्त्रभृता वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः। चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात्। समावर्तो अनिवृत्तात्मा दुर्जयो दुर्तिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः। इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुंदरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृंगी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधो डॉट औदुम्बरो अश्वत्थ चाणूरान्ध्रनिषूदनः। सहस्रार्च्यः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिर्नघोऽचिन्त्यो भयकृत् भयनाशनः। अनु बृहत्कृशः स्थूलो गुणभिन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत् कथितो योगी योगीशः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वस्हो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्होऽर्हः प्रियकृत् प्रीतिवर्धनः। विहायस्कृतिर्ज्योतिः सुरुचिर्हुतभुग् विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग् भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षी लोकधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणा वरः। विद्वत्तमो वीतभयः पुण्यश्रवण कीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरहा रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तश्री जितमन्यु भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जन्नो जन्जन्मादि भीमो भीमपराक्रमः। आधारनिलयोधाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाण प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञप्तिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यकृत्यगी यज्ञभुक्यज्ञसाधनः। यज्ञान्तकरित्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनिः स्वयंजातो वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध नमः इति। वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी। श्रीमान नारायणो विष्णु वासुदेवो अभिरक्षतु। जय श्री हरि। इस चैनल को जरूर सब्सक्राइब जरूर करें, जिससे हर वीडियो आपके पास समय पर पहुंच जाए। साथ ही साथ इसे लाइक और शेयर करना भी नया भूलें। मिलते हैं अगली वीडियो में। अगली वीडियो में हम लेके आएंगे आपके के लिए संस्कृत श्लोक हिंदी अर्थ सहित। तब तक के लिए देवाय नमः। श्री हरि श्रीमन नारायण नारायण हरि हरि।